वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवदाय च दुर्वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च आलाद्याय च नमः शष्प्याय च फेन्याय च नमः सिकत्याय च प्रभायाय च नमः हिरण्याय च प्रपथ्याय च नमः किंशीलाय च क्षयणाय च नमः कपर्दिने च पुलसतये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेयाय च नमः काट्याय च गर्रेष्ठाय च नमो हृदयाय च निविष्प्याय च नमः